नमो दुन्दुभ्याय चाहनन्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धृष्णवे च प्रमृषाय च नमो धृष्णवे च प्रमृषाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो दूताय च प्रहिताय च नमो दूताय च प्रहिताय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमो निषङ्गिणे चेषु धीमते च नमो निषङ्गिणे चेषु धीमते च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमस्तीक्ष्णे शवे चायुधिने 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 च शवे शचना नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमस्तीक्ष्णे शवे चायुधिने च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धीमते च नमस्तीक्ष्णे शवे चायुधिने च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु धीमते च नमस्तीक्ष्णे शवे चायुधिने च शवे where you're not saying shave, you're saying something Shave. shave, yeah. Sha. Tikshne Shave. Tikshne Shave. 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 Tikshne Shave. Shave na bachko.
नमः स्वायुधाय च सुधन्वने च नमः स्वायुधाय च सुधन्वने च नमः स्वायुधाय सुधन्वने च नमः स्वायुधाय सुधन्वने च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूदाय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय सुधन्वने च नमस्कृत्याय च पत्याय च नमस्कृत्याय च पत्याय च नमस्कृत्याय च पत्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूदाय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमस्कृत्याय च पत्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमस्कृत्याय च पत्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः काट्याय च नीप्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमः सूर्याय च सरस्याय च नमः सूर्याय च सरस्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूदाय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च
सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो दुन्दुभ्याय चारणन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च. When I say Namo, don't give a pause. Giving too long a pause. So every Namo, it's like a full stop. So just control that, okay? Namo Nandyaya cha Vaishantaya cha. नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमः कूप्याय च भट्याय च नमः कूप्याय च भट्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः युधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नान्द्याय च वैशन्याय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च नाद्याय च वैशन्ताय च नमः कूप्याय शान्ताय यलसरितं not at ta just remember that वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय cha vatyaya cha we stop there yeah नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः
तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो नमो वर्ष्याय च वर्ष्याय च नमो वर्ष्याय चावर्ष्याय च नमो वर्ष्याय नमो वर्ष्याय चावर्ष्याय च नमो मेद्याय च विद्युत्याय च नमो मेद्याय च विद्युद्याय च नमो मेद्याय च विद्युद्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेद्याय च विद्युद्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेद्याय च विद्युद्याय च व्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूदाय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नान्द्याय च वैशन्दाय च नमः कूप्याय च वर्त्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युद्याय च
नम इन्द्रियाय चातप्याय च नम इन्द्रियाय चातप्याय च नम इन्द्रियाय चातप्याय च नमो वात्याय च रेश्मियाय च नमो वात्याय च रेश्मियाय च नमो वात्याय च रेश्मियाय च रेश्मियाय च नमो वात्याय च रेश्मियाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूदाय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सून्द्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नम इन्द्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नमः ईग्रियाय च तप्याय च नमो वाद्याय च रेश्मियाय च नमो दुन्दुभ्याय चाहनन्याय च नमो कृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च नमो वास्तव्याय च वास्तुवाय च नमो वास्तव्याय च वास्तुवाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूदाय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो
नाद्याय च वैशन्दाय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च नमो दुन्दुभ्याय चाहनन्याय च नमो वृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वाद्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च. And you say Namaswayudaya, you join up. Okay, Namaswayudaya. 6. नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च.